श्रीप्रत्यङ्गिरा सर्वार्थसाधककवचम्। देव्य उवाच भगवन् सर्वधर्मज्ञ सर्वशास्त्रार्थपारग देव्याः प्रत्यङ्गिरायाश्च कवचं यत्प्रकाशितम् सर्वार्थसाधनं नाम कथयस्व मयि प्रभो। भैरव उवाच शृणु देवि प्रवक्ष्यामि कवचं परमाद्भुतं सर्वार्थसाधनं नाम त्रैलोक्ये चातिदुर्लभं सर्वसिद्धिमयं देवि सर्वैश्वर्यप्रदायकम् पठनाश्रवणान्मर्त्यस्त्रैलोक्यैश्वर्यभाग् भवेत् सर्वार्थसाधकस्यास्य कवचस्य ऋषिः शिवः छन्दो विराट् पराशक्तिर्जगद्धात्री च देवता धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः विनियोगः ॐ श्री सर्वार्थसाधककवचस्य शिवऋषिः विराट् छन्दः श्रीमत्प्रत्यङ्गिरा देवता हैं बीजं ह्रीं शक्तिः श्रीं कीलकं श्री सदाशिवदेवता प्रीत्यर्थे पाठे विनियोगः ॐ प्रणवं मे शिरः पातु वाग्भवं च ललाटकं ह्रीं पातु दक्षनेत्रं मे लक्ष्मीर्वामसुरेश्वरी प्रत्यङ्गिरा दक्षकर्णवामे कामेश्वरी तथा लक्ष्मीः प्राणं सदा पातु वदनं पातु केशवः गौरी तु रसनां पातु कण्ठं पातु महेश्वरः स्कन्धदेशं रतिः पातु भुजौ तु मकरध्वजः शङ्खनिधिः करौ पातु वक्षः पद्मनिधिस्तथा ब्राह्मी मध्यं सदा पातु नाभिं पातु महेश्वरी कौमारी पृष्ठदेशं तु गुह्यं रक्षतु वैष्णवी वाराही च कटिं पातु चैन्द्री पातु पदद्वयम् भार्यां रक्षतु चामुण्डा लक्ष्मी रक्षतु पुत्रकान् इन्द्रः पूर्वे सदा पातु आग्नेय्यामग्निदेवता याम्येयमः सदा पातु नैऋत्यां निरुतिस्तथा पश्चिमे वरुणः पातु वायव्यां वायुदेवता सौम्यां सोमः सदा पातु चैशान्यामीश्वरो विभुः ऊर्ध्वं प्रजापतिः पातु यधश्चानन्तदेवता राजद्वारे श्मशाने तु अरण्ये प्रान्तरे तथा जले स्थले चान्तरिक्षे शत्रूणां निग्रहे तथा एताभिः सहिता देवी चतुर्बीजा महेश्वरी प्रत्यङ्गिरा महाशक्तिः सर्वत्र मां सदावत् फलश्रुति इति ते कथितं देवी सारात् सारं परात् परं सर्वार्थसाधनं नाम कवचं परमाद्भुतम् अस्यापि पठनात् सद्यः कुबेरोऽपि धनेश्वरः इन्द्राद्या सकला देवात्
धारणात् पठनाद्यतः सर्वसिद्धीश्वरो सन्तः सर्वैश्वर्यमवाप्नुयुः प्रीतिमन्येन्यतः कृत्वा कमला निश्चला गृहे वाणी च निवसेद्वक्त्रे सत्यं सत्यं न संशयः यो धारयति पुण्यात्मा सर्वार्थसाधनाभिधम् कवचं परमं पुण्यं सोऽपि पुण्यवतां वरः सर्वैश्वर्ययुतो भूत्वा त्रैलोक्यविजयी भवेत् पुरुषो दक्षिणे बाहौ नारी वामभुजे तथा बहुपुत्रवती भूयाद्वन्द्यापि लभते सुतम् ब्रह्मास्त्रादीनि शास्त्राणि नैव कृन्तन्ति तत्तनुम् एतत् कवचमज्ञात्वा यो जपेत् परमेश्वरीं दारिद्र्यं परमं प्राप्य सोचिरान् मृत्युमाप्नुयात् श्रीरुद्रयामलतन्त्रे पञ्चाङ्गखण्डे प्रत्यङ्गिरायाः सर्वार्थसाधनं नामकं कवचं परिपूर्णम्।